28வது தசகம் மகாலட்சுமி அவதாரம் கல்யதாம் ராகம். கரலம் தரலானலம் புரஸ்தாத் ஜலதேருத்விஜகாய காலகூடம் அமரஸ்துதி வாதமோத நிக்ன गिरिशस्तन्निभौ भवत्प्रियार्थं विमतस्तु सुरासुरेषु जाता सुरभित्तां ऋषिषु न्यस्ताश्रितात्मन् हयरत्नम भूतते परत्नं द्युतितरुश्चाभ्रसरस् सुरेषु तानि. శ్రీ మహాలక్ష్మి అవతార శ్లోకం. జగదీశ భవత్పరా దదానీం కమనీయా కమలా బభూవ దేవి అమలామవలోక్య యాం విలోల సకలోపి సబృహ్యాం బభూవ లోకః. త్వయి తత్తహృతే తథైవ దేవ్యై త్రిదశేంద్రమణిపీఠికాం వ్యధారీన్ सकलोपहृता विशेषणीयैः ऋषयस्त्वां श्रुतिर्भिरभ्यसिञ्चन् अभिषेकजलानुपातिमुक्त त्वदपाङ्गैरवभूषिताङ्गवल्लीं मणिकुण्डलपीतचेलहार प्रमुखैस्ताममराधयोन्वभूषन् वरणस्रजमात्तभृङ्गनादां ददति सा कुचकुम्भमन्यदा मन्दयाना पथसिञ्चितमञ्जुनुपुरा त्वं गलितव्रीलविलासमाससाद गिरीशदृघ्नानिति सर्वदेवान् गुणभाजोऽभ्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यनया विदिव्यमाना पुरसा तरसा ममानि दैनां भुवनानां जननीमनन्यभावं त्वतुरो विवलसत्तीक्ष्णश्री परिवृष्टया परिपुष्टमास विश्वम् अतिमोहन विप्रमाददानीं मदयन्ती खलु वारुणी निरागात् तमसः पदविमतास्त्वमेनाम् अतिसम्माननया महासुरेभ्यः. श्रीहरये नमः. धन्वन्तरि अवतार श्लोकम्. करुणाम्बुधसुन्दरस्तथा त्वं ननु धन्वन्तरिरुत्थितोऽम्बुरासेः अमृतं कलशे वहन्कराभ्याम् अखिलार्थं हरमारुतालये च. सर्वत्र गोविन्दनाम संकीर्तनं. गोविन्द गोविन्द.